सेनित्ससेदु भुवित्ससेदु इदु भुविदिदु होता होत विदिदु होता होता होत बुहोता सस होत बुहोता सह होता सस होता होता सो अत्फरान् अत्फरान् स होता होता सो अत्फरान् सो अत्फरान् अत्फरान् ससो अत्फरान् ससो अत्फरान् ससो अत्फरान् सः अध्वरान् ससो अध्वरान् अध्वरान् सरुदोन् ऋदोन् सो अध्वरान् अध्वरान् सरुदोन् सरुदोन् ऋदोन् सरुदोन् कल्पयाति कल्पयात्युदोन् सरुदोन् कल्पयाति ऋतोन् कल्पयाति कल्पयात्युदोन् ऋतोन् कल्पयाति कल्पयातीति कल्पयाति यद्वाहिष्ठं वाहिष्ठं यद्वाहिष्ठं तद्वाहिष्ठं यद्वाहिष्ठं तद् वाहिष्ठं तद्वाहिष्ठं वाहिष्ठं तदग्नये अग्नये तद्वाहिष्ठं वाहिष्ठं तदग्नये तदग्नये अग्नये तत्तदग्नये बृहत् बृहदग्नये तत्तदग्नये बृहद् अग्नये बृहत् बृहदग्नये अग्नये बृहदर्चार्च बृहदग्नये अग्नये बृहदर्च बृहदर्चार्च बृहत् बृहदर्च विभावसो विभावसो अर्च बृहत् बृहदर्च विभावसो अर्च विभावसो विभावसो अर्चार्च विभावसो विभावसो इति विभावसो महिषीमेव महिषी महिषी भत्वत्पदिव महिषी महिषी भत्वद् इवत्वत्पदिवे भत्वद्रयी रजिस्पदिवे भत्वद्रयिः त्वद्रयी रजिस्त्वद्रजिस्त्वद्रजिस्त्वद्रजिस्त्वद् रजिस्त्वद्रयी रजिस्त्वद्वाजा वाजास्त्वद्रयी रजिस्त्वद्वाजा त्वद्वाजा वाजास्त्वद्वाजा उदुद्वाजास्त्वद्वाजा उद वाजा उदुद्वाजा वाजा उदीरत ईरत उद्वाजा वाजा उदीरते उदीरत ईरत उदुदीरते ईरत इदीरते अग्ने त्वन्द्वमग्ने ग्ने त्वं भारज भारज त्वमग्ने त्वं भारज त्वं भारज भारज त्वं भारजानव्यो नव्यः पारज त्वं भारजानव्यः पारजानव्यो नव्यः पारय पारजानव्यो अस्मानस्मान्नव्यः पारय पारजानव्यो अस्मान् नव्यो अस्मानस्मान्नव्यो नव्यो अस्मान् स्वस्तिभिः स्वस्तिभिरस्मान्नव्यो नव्यो अस्मान् स्वस्तिभिः अस्मान् स्वस्तिभिः स्वस्तिभिरस्मानस्मान् स्वस्तिभिरत्यति स्वस्तिभिरस्मानस्मान् स्वस्तिभिरति स्वस्तिभिरत्यति स्वस्तिभिः स्वस्तिभिरति दुर्गाणि दुर्गाण्यति स्वस्तिभिः स्वस्तिभिरति दुर्गाणि स्वस्तिभिरिति स्वस्तिभिः अति दुर्गाणि दुर्गाण्यत्यति दुर्गाणि विश्वा विश्वा दुर्गाण्यत्यति दुर्गाणि विश्वा दुर्गाणि विश्वा विश्वा दुर्गाणि दुर्गाणि विश्वा दुर्गाणीति दुर्गाणि विश्वेति विश्वा पूश्च तपोः पूश्च पृथ्वी पृथ्वी तपोः पूश्च पृथ्वी च पृथ्वी पृथ्वी च पृथ्वी बहुला बहुला पृथ्वी च पृथ्वी बहुला पृथ्वी बहुला बहुला पृथ्वी पृथ्वी बहुला नो नो बहुला पृथ्वी पृथ्वी बहुला नः बहुला नो नो बहुला बहुला न उर्व्युर्वी नो बहुला बहुला न उर्वी न उर्व्युर्वी नो न उर्वी भव भवोर्वी नो न उर्वी भव उर्वी भव भवोर्व्युर्वी भव तोकाय तोकाय भवोर्व्युर्वी भव तोकाय भव तोकाय तोकाय भव भव तोकाय तनयाय तनयाय तोकाय भव भव तोकाय तनयाय तोकाय तनयाय तनयाय तोकाय तोकाय तनयाय शकौषन्दनयाय तोकाय तोकाय तनयाय शम्
तनयाय शकोशन्दनयाय तनयाय संयोर्योशन्दनयाय तनयाय संयोर्योशकोशयोः योरिदयोः त्वमग्ने अग्ने त्वन्वमग्ने प्रतपा प्रतपा अग्ने त्वन्वमग्ने प्रतपाः अग्ने प्रतपा प्रतपा अग्ने अग्ने प्रतपास्कसि प्रतपा अग्ने अग्ने प्रतपासि प्रतपास्कसि प्रतपा प्रतपासि देवो देवोऽसि प्रतपा प्रतपासि देवः प्रतपायिति प्रतापाः असि देवो देवोऽस्कसि देवा देवोऽस्कसि देवा देवा देवो देव आमर्त्येषु मर्त्येष्वा देवो देव आमर्त्येषु आमर्त्येषु मर्त्येष्वा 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 मर्त्येषु मर्त्येष्वा एत्या वैयज्ञेषु यज्ञेषु त्वन्वैयज्ञेष्वीड्यलीड्यो यज्ञेषु त्वन्वैयज्ञेष्वीड्यः यज्ञेष्वीड्यलीड्यो यज्ञेषु यज्ञेष्वीड्यः ईड्यलिदीड्यः यद्वो वो यद्यद्वो भयं भयं वो यद्यद्वो भयं वो भयं भयं वो भयं प्रमिनाम प्रमिनाम भयं वो भयं प्रमिनाम वयं प्रमिनाम प्रमिनाम वयं वयं प्रमिनाम व्रतानि व्रतानि प्रमिनाम वयं वयं प्रमिनाम व्रतानि प्रमिनाम व्रतानि व्रतानि प्रमिनाम प्रमिनाम व्रतानि विदुषां विदुषां व्रतानि प्रमिनाम प्रमिनाम व्रतानि विदुषां प्रमिनामेति प्रमिनाम व्रतानि विदुषां विदुषां व्रतानि व्रतानि विदुषां देवा देवा विदुषां व्रतानि व्रतानि विदुषां देवाः विदुषां देवा देवा विदुषां विदुषां देवा अविदुष्टरासो विदुष्टरासो देवा विदुषां विदुषां देवा अविदुष्टरासः देवा अविदुष्टरासो विदुष्टरासो देवा देवा अविदुष्टरासः अविदुष्टरास इत्यविदुः तरासः अग्निस्तत्तदग्निरग्निस्तद्विश्वं विश्वं तदग्निरग्निस्तद्विश्वं तद्विश्वं विश्वं तत्तद्विश्वमा विश्वं तत्तद्विश्वमा विश्वमा विश्वं विश्वमा पृणाति पृणात्या विश्वं विश्वमा पृणाति आपृणाति पृणात्या पृणाति विद्वान् विद्वान् पृणात्या पृणाति विद्वान् पृणाति विद्वान् विद्वान् पृणाति पृणाति विद्वान् येभिर्येभिर्विद्वान् पृणाति पृणाति विद्वान् येभिः विद्वान् येभिर्येभिर्विद्वान् विद्वान् येभिर्देवान् देवान् येभिर्विद्वान् विद्वान् येभिर्देवान् येभिर्देवान् देवान् येभिर्येभिर्देवानो ऋतुभिर्देवान् येभिर्येभिर्देवानो ऋतुभिः देवागो ऋतुभिर्देवान् देवागो ऋतुभिः कल्पयाति कल्पयात् ऋतुभिर्देवान् देवागो ऋतुभिः कल्पयाति ऋतुभिः कल्पयाति कल्पयात् ऋतुभिः कल्पयाति ऋतुभिः कल्पयातीति कल्पयाति विमिमे त्वा वयस्पतिम् देवानां धेनुगो सुदुःखामनपस्फुरन्तीम् इन्द्रः सोमं पिबतु क्षेमो अस्तु नः श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम् విచారించితే కద్దు వేసరితేనే లేదు విచారించితే కద్దు మూసినది కీలు ముంచి వివేకులకు వేసరితేనే లేదు విచారించితే కద్దు మూసినది కీలు ముంచి వివేకులకు వేస
విచారించితే కద్దు మూసినదిదే కీలు ముంచి వివేకులకు వేసరితేనే లేదు విచారించితే కద్దు మూసినదిదే కీలు ముంచి వివేకులకు వేసరితేనే లేదు విచారించితే కద్దు వేసరితేనే లేదు విచారించితే కద్దు విచారించితే కద్దు విచారించితే కద్దు విచారించితే ఉయ్యాల బాలును చెదరు కడు నొయ్య నొయ్య నొయ్యనుచు ఉయ్యాల బాలును చెదరు కడు నొయ్య నొయ్య నొయ్యనుచు ఉయ్యాల లాలి లాలి లాలి
ರಾಮ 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 ಸೀತಾ ರಾಮ ಎನ್ನಿರೋ ಓ ರಾಮ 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 ಸೀತಾ ರಾಮ ಎನ್ನಿರೋ ಅಮರಪತಿಯ ದಿವ್ಯ ನಾಮ ಅಂದು ಬೋಧಗರೋ ರಾಮ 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 ಸೀತಾ ರಾಮ ಎನ್ನಿರೋ ಭರದಿಯ ಬನ ಭಟರು ಬಾರೋ ಹೊರಡಿರದು ಬೇಟೆ ಮೋರಿಯೇ ಭರದಿಯ ಬನ ಭಟರು ಬಾರೋ ಹೊರಡಿರದು ಬೇಟೆ ಮೋರಿಯೇ ಕೋರಳಿಗಾತ್ಮ ಸೇರಿದಾಗ ಹರಿಯ ನಾಮ ಓದಗದೋ ಕೋರಳಿಗಾತ್ಮ ಸೇರಿದಾಗ ಹರಿಯ ನಾಮ ಓದಗದೋ ರಾಮ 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 ಸೀತಾ ರಾಮ ಎನ್ನಿರೋ ಕೆಟ್ಟ ಜನ್ಮದಲ್ಲಿ ಹುಟ್ಟಿ ದುಷ್ಟ ಕರ್ಮ ಮಾಡಿ ಕೆಟ್ಟ ಜನ್ಮದಲ್ಲಿ ಹುಟ್ಟಿ ದುಷ್ಟ ಕರ್ಮ ಮಾಡಿದೆ ಬಿಟ್ಟು ಹೋಗುವಾಗ ಪುರದರ ವಿಠಲನ ಧ್ಯಾನ ಓದಗಲೋ ಬಿಟ್ಟು ಹೋಗುವಾಗ
ಓಂ